नमस्ते। कथाकौमुदी इति कल्किकथामञ्जर्याः कथाश्रवणकार्यक्रमे सर्वेषां स्वागतं। प्रार्थनाम् उक्त्वा वयम् आरम्भं कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। अद्य अस्माकं विशेष अतिथिरूपेण आगतवान् अस्ति श्रीमान् रामचन्द्रन् महोदयः। स्वागतं महोदय। महोदयः अस्माकं दक्षिणक्षेत्र संघटन संयोजकः अस्ति। महोदयः अद्य अभिप्रायकथनम् अपि करिष्यति कथायाः अनन्तरम्। अद्यतन कथा अस्ति संख्या 888 इति। अद्य कथां वक्ष्यति श्रीमान् श्रीधर महोदयः। श्रीधर महोदयः अस्माकं प्रान्तस्य गीतासंयोजकः अस्ति। अद्य वयं कथायाः श्रवणं कुर्मः। सर्वेभ्यः नमस्कारः। अद्यतन कथायाः शीर्षकम् अस्ति संख्या 888। अत्र सिद्धान्तत्रयं निरूपयितुं निश्चितवान् अस्मि। तथा च प्रथमसिद्धान्तः अस्ति इच्छा कदापि विफला न भवति। द्वितीयः ज्योतिष्यम् अवश्यं फलति। तृतीयः अन्ययुगविषये न जानामि, कलियुगे तु साधुः सुखमनुभवति, दुष्टः दुःखमनुभवति इत्यत्र न कोऽपि निश्चयः। एतत् सिद्धान्तत्रयमपि अनिश्चितमेव। एतत् सिद्धान्तत्रयस्य परस्परं कः सम्बन्धः इति भवन्तः पृच्छन्ति वा? अस्तु, अहमेकं प्रश्नं पृच्छामि। मुत्तल्लै नगरस्य केन्द्रकारागृहे 9मे प्रविभागे 12 प्रकोष्ठे 888 इति संख्याकस्य कारागृहवासिनः विषये भवन्तः श्रुतवन्तः वा? न श्रुतवन्तः चेत् अहं श्रावयामि। पृच्छन्तु, भवान् कथं जानाति इति। तद्विवरणं प्रथमं करिष्यामि। पूर्वोक्ते कारागृहे तस्मिन्नेव प्रविभागे 11 प्रकोष्ठे मया किञ्चित् कालं वस्तव्यम् आपतितम्। अय्यो, एतस्य पुनः कारणं कथनीयं किल? नो चेत् कथाम् अत्रैव त्यक्त्वा भवन्तः गच्छन्ति। एकस्य प्रश्नस्य सत्यकथनमेव मम कारावासस्य कारणम्। अयि भोः महाशयाः, अयं कलिकालः इति भवतां पुनः स्मारयामि। प्रष्टा एकः आङ्ग्ल अधिकारी। सः उन्नते आसने उपविष्टः आसीत्। अहं तु अपराधिनः पञ्जरे आसम्। मदपेक्षया सः 2 वर्षेभ्यः ज्येष्ठः स्यात्। ममापि स्वाभिमानः न भवति किम्? समग्रस्य भारतस्य स्वाभिमानपरिरक्षणं मम शिरसि एव आरोपितम् इति मम चिन्तनम्। सेडिशन्, राजद्रोहः इति पदस्य अर्थं भवान् जानाति वा इति आङ्ग्लाधिकारी पृष्टवान्। ओ,
सम्यक् जानामि महोदय, गतात् एकस्मात् वर्षात् तस्मिन्नेव कार्ये निरतः आसम् इति अवदम्। मण्डूकस्य विनाशः तस्य रटनेन भवति किल? एवमेव अहमपि न जानामि इति यदि अवदिश्यं तर्हि कदाचित् सः आङ्ग्लाधिकारी मां मुग्धः अयं बालः इति विमोचितवान् स्यात्। सत्यकथनस्य फलम् एकस्य वर्षस्य तीव्रकारावासः। मम कोऽपि दोषः नास्ति, सर्वेपि कालस्य कलापः। मम बहिर्गमनात् परं ज्योतिषज्ञाः अवदन् यत् मम जातके एकवर्षस्य कारावासः लिखितमस्ति इति। साधु, अहं कथं मुत्तल्लै नगरस्य केन्द्रकारागृहे 9मे प्रविभागे 11 प्रकोष्ठे वासं प्राप्तवान् इति ज्ञातवन्तः खलु? अधुना आरम्भे यत्र स्थगितं ततः एव आरभ्य मम पार्श्वप्रकोष्ठे 888 संख्यावतः कारावासिनः विषये कथयामि। 888 संख्यावतः कारावासिनः पूर्वाश्रमस्य नाम केशवलुः। तस्य विषये कारागृहीयाः निरीक्षकाः अन्ये कारागृहवासिनः बहुविधकथाः उक्तवन्तः। सः महान् वेषधारी, बहुअधिकं धनं कुत्रचित् भूमिगतं कृत्वा अत्र निर्धनः इव नटति इति उक्तवन्तः। येषां कारावासिनाम् अचिरादेव कारावासः अवसितः तादृशाः जनाः तस्य निकटमागत्य कृपया धनं यत्र भूगतं कृतं तद् वदतु इति बहु याचनां कुर्वन्ति स्म। नास्ति, न जानामि इति तस्य कथने कोऽपि विश्वासः न करोति। इदं सर्वं निरीक्षमाणस्य मम कौतूहलं वर्धितम्। कदाचित् भानुवासरे आवां यदा कारागृहस्य प्राङ्गणे उपविष्टौ तदा भवतः चरित्रं संक्षेपेण कथयतु इति अहं पृष्टवान्। मम दृष्ट्या तु सः दोषरहितः, असत्यवक्ता च सः न स्यात् इत्येव मम प्रत्ययः। तस्य मुखम् अवलोक्यते चेदेव अवगम्यते। निजचरित्रस्य तस्य कथनशैली अपि तादृशी एव आसीत्। अतः तेन उच्चारिते प्रत्येकं पदे अहं विश्वासं कृतवान्। किन्तु तेन यथा कथितं तथैव कथनं तु मम न साध्यम्। अहं तु एकसन्तग्राही नास्मि, किञ्च सर्वेषां विषयाणां प्रकाशनमपि न युक्तं स्यात्। मुख्यतया तं सिङ्गपूर् निवासिनम् उद्दिश्य तेन यानि शापवचनानि उच्चारितानि तानि पत्रिकायां लेखनयोग्यानि न भवन्ति। अतः मम शैल्या अहं केशवलुः इत्यस्य चरित्रं संक्षिप्य कथयामि। मेल्कुडी ग्रामे नायुडु वीथि प्रमुखा। तस्य ग्रामस्य सर्वेपि धनिकाः अधिकारवन्तः च तत्रैव वसन्ति स्म। केचन परम्परागततया धनिकाः, केचन प्रयत्नेन धनिकाः जाताः। कश्चित् तण्डुलादिकं बहुमूल्येन विक्रीय धनार्जनं कृतवान्। अन्यः कश्चित् करं दत्त्वा तस्य अधिकां वृद्धिं संगृह्य वित्तेषः जातः। अपरः मलाय देशं गत्वा ततः धनं सम्पाद्य आगतः। एवञ्च केशवलुः तस्य पुरतः एव बहवः धनिकाः जायमानाः सन्ति इति पश्यन् आसीत्। किन्तु तस्य वर्तमानायाम् आर्थिकपरिस्थितौ तावत् कोऽपि क्षयः न आसीत्, नापि वृद्धिः। सः तु किं कुर्यात्? तेन धनसम्पादनाय चिता वृत्तिः तादृशी कृषिः। कृषिवृत्त्या श्रीमान् जातः इति
कुत्रापि श्रुतमस्ति वा? भाटकार्थं कृषिभूमिं स्वीकृत्य कृषिकार्यं प्रवर्तितवान्। तेन विद्यमानस्य अपि वित्तस्य हस्ताच्युतिः प्रसक्ता। अतः तत्सर्वं परित्यज्य स्वकीयायां भूमौ एव कृषिकर्म अनुवर्तितवान्। सः अपि धनिकः भवितुम् इच्छति स्म। यदा प्रतिवेशिनः सर्वे धनिकाः जायमानाः तदा एषः तद् इच्छारहितः भवति किम्? किमेषः परिव्राजकः? ह्यः ये भोजनार्थमपि कष्टम् अनुभवन्ति स्म ते सर्वेपि अट्टत्रयात्मकं भवनं निर्मितवन्तः इति तस्य पत्नी तदा तदा स्मारयति स्म। शान्ता भव, यदा भाग्योदयः भवति तदा सर्वं प्राप्यते एव इति सः समाधानं वदति स्म। एवम् उक्त्वा उक्त्वा सः एव अध्यवसायं प्राप्तवान् यत् केनापि द्वारेण सः सौभाग्यं प्राप्नोत्येव इति। कथं सः सौभाग्यं भवति इति तन्मार्गाणां विषये अविरतं चिन्तनं करोति स्म सः। अन्ततः भूगतनिधिः इत्यत्र स्थैर्यं प्राप्नोत् तस्य चिन्तनं। ततः अग्रे गन्तुम् अनिच्छन् तस्य मनः तत्रैव स्तब्धम् अतिष्ठत्। सौभाग्यप्राप्तेः नान्यः मार्गः तस्य प्रतिभाति स्म। नदीतीरात्, तृणक्षेत्रात्, वीथ्याः, कृषिभूमेः, गृहस्य पृष्ठतः, शाकसस्यानाम् अधः, गृहस्य प्रशालायाः मध्यभागात्, घटे, लघुकलशे, पेटिकायां च निधिं लब्ध्वा इति साहसं बह्वीषु रात्रिषु जागृतः सः। परिस्थितौ एवं विद्यमानायां सिङ्गपुरतः कश्चित् मेल्कुडिग्रामम् आगतः। यत्र केशवलुः वसति तस्याः वीथ्याः अग्रभागे पृथक् स्थितं महदेकं गृहं भाटकार्थं गृहीत्वा सः सिङ्गपुरीयः वस्तुम् आरब्धवान्। तस्य गृहे पाचकानृते नान्यः। जनैः सह सहजतया व्यवहरणशीलः नासीत् सः। सः किमर्थं तत्र वसति इत्यस्मिन् विषये बहवः बहुविधकारणानि उक्तवन्तः, किन्तु न कस्यापि निश्चयः। सः सिङ्गपुरस्थः ज्योतिष्ये निपुणः इति विज्ञाय तेन सह कथञ्चित् मैत्री सम्पादनीया इति केशवलुः प्रतपति स्म। एकदा सः सिङ्गपुरीयः मार्गे तिष्ठन् अत्र शाकादिकं सम्यगेव न उपलभ्यते इति कथयन् आसीत्। केशवलोः गृहस्य पृष्ठतः उत्पद्यमानानां शाकानां विषये ग्रामे बहु प्रसिद्धिः आसीत्। अतः निकटे स्थितः केशवलुः अग्रिमे दिने सिङ्गपुरीयस्य गृहं प्रति शाकानि आनयामि इति प्रतिश्रुतवान्। अनेन च एतौ परिचितौ जातौ। परिचयः मैत्रीभावं प्राप्नोत्। एकदा ज्योतिष्यविषये भाषणवेलायां केशवलुः अपृच्छत्, कश्चित् भूगतनिधिं प्राप्नोति न वेति ज्योतिष्येन ज्ञातुं शक्यते किम् इति। निश्चयेन शक्यते इति सः सिङ्गपुरीयः अकथयत्। एतस्य केभ्यश्चित् दिनेभ्यः परं यदा सिङ्गपुरीयः केशवलु गृहमागतः तदा केशवलुः स्वीयं जातकं तस्मै प्रादात्। बहुकालं यावत् गणनादिकं कृत्वा सः वक्तुं प्राक्रमत। एतत् जातकवतः पत्नी उत्तमा, चतस्रः पुत्र्यः, द्वौ पुत्रौ, वृत्तिः कृषिः, नाधिकः लाभः तत्र, किन्तु सुखजीवनम्। अपत्येषु एकं मृतं स्यात्। एतत् सर्वं सत्यं खलु? आम्, सत्यं सत्यं, समग्रमपि सत्यम्
साधु। एवं चेत् सविश्वासम् अहं कथयामि यत् एतत् जातकवतः किञ्चन वैशिष्ट्यमस्ति। केशवलोः हृदयं पट्पट् इति स्पन्दनं प्रारभत। किं स्यात् तत् इत्यवदत्। न हि तस्य अकथनमेव वरम्। कथ्येत चेत् भवान् न विश्वसेत्। अतः कथनेन किम्? तथा न वक्तव्यम्। ज्योतिष्ये सदापि मम विश्वासः भवति। अधुना तु सः विश्वासः अतितरां वर्धितः। भवतु, भवान् विश्वसितु न वा, अहं तु कथयाम्येव। एतत् जातकवतः भूगतनिधिः प्राप्यते एव। सः नेच्छति चेदपि लभ्यते एव। केशवलोः हृदयं क्षणमेकं स्तब्धमिव अभवत्। भोः, इतोपि किञ्चित् विस्तरेण कथयतु। कदा, कुत्र वा लभ्येत? तावत् विवरणं वक्तुं शक्यते वा इत्यपृच्छत् सः। इदं वचनं यदि फले तर्हि तस्य गृहस्य पृष्ठतः स्थितेभ्यः वृन्ताकसस्येभ्यः पाकार्थं योग्यानि बृहत्कण्डोलमितानि वृन्ताकानि अस्मै सिङ्गपुरीयाय दातव्यानि इति विचारः उग्रतया उत्पतत् चित्तवृत्तितरङ्गाणां मध्ये आविर्भवति स्म केशवलोः मानसे। किञ्चित् वक्तुं शक्यते। 24तमे वयसि, तन्नाम अस्मिन्नेव वर्षे, भूगतनिधिः स्वगृहे एव प्राप्येत। तस्य जलसम्बन्धः अस्ति इति भाति। तस्य अर्थः कः इति मम स्पष्टं नास्ति। तस्मिन् दिने रात्रौ केशवलुः 8:30 शयितवान्। शयनसमनन्तरं स्वपतः तस्य तदा निद्रा न आगता एव। खनित्रम् अन्विष्य गृहस्य पृष्ठतः गतवान्। शुनकः तत्र शब्दं करोति स्म। तत्र अधिके प्रदेशे वृन्ताकं, भिण्डीनकम् इत्येवमादीनि शाकानि तत्र सपुष्टि स्थितानि आसन्। तत्र एकः प्रदेशः सस्यविहीनः आसीत्। केशवलुः तत्र खनित्रप्रयोगम् आरब्धवान्। प्रयत्नेन यल्लभ्यते तदर्थं प्रयासः करणीयः एव। भूगतनिधिः अदृष्टवशादेव लभ्यते इत्यत्र खायते तत्र यत् निधिः अवश्यं लभ्यते एव इति निश्चयेन समग्रं तं निस्सस्य प्रदेशम् आपाततः खनितवान्। तदवसरे ज्योतिष्कः जलसम्बन्धः अस्ति इति यदुक्तवान् तत् स्मृतिपथम् आगतम्। अतः तं प्रदेशं द्विधा विभज्य अगाधतया खनितुम् आरब्धवान्। कटिपर्यन्तं खननं जातम्। भूगतनिधेः न कापि सूचना आसीत्। प्रभातकालः सन्निहितः। गर्तः एवमेव परित्यज्यते चेत् प्रतिवेशिनः सन्देहः उत्पद्येत इति चिन्ता अभवत्। खातां मृत्तिकां गर्ते प्रपूर्य प्रातः 5:00 गत्वा सुप्तः। अघटिपूर्वोऽयं केशवलोः 8:00 स्वापः। तदिदं दृष्ट्वा तस्य पत्नी तम् उत्थापितवती। उत्थाय यदा केशवलुः गृहस्य पृष्ठभागं गतः, तदर्थं प्रतीक्षमाणः इव स्थितः प्रतिवेशी नारायणः, किं भोः, भूमेः तं कोणं कदा खातवान्? सायङ्कालपर्यन्तं तत्र किमपि नोपलिक्षितम् आसीत् इत्यपृच्छत्। केशवलुः असाधारणं कोपं प्राप्तवान् तस्मिन् विषये। ह्यः निद्रा न आगता, समीचीनः चन्द्रप्रकाशः आसीत् इत्यतः किञ्चित् खननकार्यं कृतवान् ह्यः रात्रौ इत्युक्त्वा अन्तः आगतवान्। अग्रिमे दिने अमावास्या इति तदानीमेव केशवलोः स्मृतिपथम् आगतम्।
अन्यायमिदं स्वकार्यविषये एव जनाः किमर्थं न चिन्तयन्ति इति उपांशु प्रलपितवान् सः। तस्मिन् दिने यथा पूर्वं सार्धाष्टवादने कटे शयितवान् केशवलुः। गतायां रात्रौ जागरणं कृत्वा बहुकार्यं कृतम् इत्यतः शरीरक्लेशः महान् आसीत्। श्वः एतद् विषये पश्यामः इति चिन्तितवान् सः। तदा विचारान्तरं स्मृतिपथम् आगतम्। सिङ्गपुरीयः उत्तमः एव, किन्तु कालेऽस्मिन् कः वा विश्वसितुं योग्यः? तथापि जातकानुसारं मम एव किल भूगतनिधेः प्राप्तिः इत्येवं चिन्तयन् सुखस्वापे निमग्नः सः। सिङ्गपुरीयः सखनित्रं निजगृहस्य पृष्ठतः स्थितः इति स्वप्ने दृष्टवान् केशवलुः। चकितः सन् जागृतः। झटिति गत्वा गृहस्य पृष्ठभागस्य द्वारम् उद्घाटितवान्। किमाश्चर्यम्! कूपस्य समीपात् कश्चन मनुष्यः पलायितवान्। इदं दृष्ट्वा यदा केशवलुः दिग्भ्रान्तः क्षणमेकं तिष्ठन् आसीत्, तावता सः मनुष्यः ततः तिरोहितः जातः। अमावास्यायाः अन्धकारः इत्यतः सः कः इति स्पष्टं नावगतम्। यावत् गृहीतं सः सिङ्गपुरीयः इत्येव अभात्। मनस्येव तस्य शापवचनानि कथयन् गृहात् खनित्रम् आनीतवान्। मध्यरात्रम् अभवत्। दूरे शृगालः रौति स्म। पर्यायक्रमेण श्वानः अभशन्। प्रतिवेशिनः नारायणस्य कासध्वनिः श्रुतः। ततश्च गड् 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 इति शब्दः श्रुतः। सः धूर्तः द्वारम् उद्घाटयन् अस्ति। अग्रिमनिमेषे सः द्वारमुद्घाट्य बहिरागच्छति। यदि खननं कुर्वन्तं मां पश्यति तर्हि निधौ लब्धे अपि न किमपि प्रयोजनं भवति। केशवलुः उदरे अस्वस्थताम् इव अनुभूतवान्। झटिति किञ्चित् स्फुरितम्। एकेन विक्रमेण कूपस्य अन्तिकं प्राप्तवान्। कूपं च प्राविशत्। कूपार्धं यदा सः अवतीर्णः तदा कस्तत्र इति ध्वनिः श्रुतः। भीतिः वर्धिता। वेगेन अवतीर्य जले निमग्नः जातः सः। कूपे ऊरुपर्यन्तं जलमासीत्। प्रायः 15 निमेषेभ्यः परं नारायणस्य गृहद्वार कीलनध्वनिः श्रुतः। कूपमध्ये स्थितः केशवलुः उपरि आगन्तुं भित्तेः समीपे पादं निक्षिप्तवान्। पादे किमपि अघट्टयत्। ताम्रघटस्य उपरि भागः इव अभात्। तस्मिन् क्षणे तस्य शिरः वेगेन अभ्रमत्। आहा, जलसम्बन्धः इदानीं खलु अवगम्यते। केशवलुः अतिवेगेन उपरि आगतः। त्वरायाः कारणात् पादयोः कम्पनम् आसीत्। कष्टेन आरोहणं कृतं तेन। कूपात् जलस्य उन्नयनाय उपयुज्यमानां रज्जुम् आनीय तस्य एकम् अग्रं स्तनौ एकस्मिन् बद्धा, अपरेण अग्रेण सह पुनः कूपम् अवतीर्य ताम्रघटस्य कण्ठे बद्धवान्। अल्पेन एव कालेन घटः जलात् बहिरागतः। न तावान् भारः, किन्तु केशवलुः ससम्भ्रमं तं घटं गृहस्य अन्तः नीत्वा द्वारं कीलितवान्। पत्नीपुत्रादयः सम्यक् स्वपन्ति इत्येतत् विनिश्चित्य घटस्य मुखपिदानं भञ्जितवान्। हस्तम् अन्तः प्रावेशयत्। कागदानि! महदाश्चर्यं! मुष्टिपरिमितं बहिः स्वीकृतवान्। ओ, 5 रूप्यकाणि 10 रूप्यकाणि च आसन्। यदा गणितं संहत्य 65,800 रूप्यकाणि। पुनश्च तानि घटे निक्षिप्य महत्यां दारुपेटिकायां संस्थाप्य कीलयित्वा सुप्तः।
निद्रा नागता इति वक्तव्यं किम्? तस्य चिन्तनसरणिः एवं क्रमेण आसीत्। भगवान् छदिं भङ्क्त्वा ददाति काले आगते सति। सौभाग्यं स्वयमेव प्राप्यते। प्रतिवेशिनः कारणादेव खलु मया कूपः प्रविष्टः। उचितकालार्थं कूपे सम्पदीयं प्रतीक्षमाणा आसीत्। भाग्यवशात् कर्मकराः इदं सर्वं न ज्ञातवन्तः। सिङ्गपुरीयः किमर्थं कूपस्य निकटे स्थितः इदानीं प्रतिभाति। श्वः एव गत्वा तस्मै धनं दत्त्वा आगन्तव्यम्। केशवलोः ज्येष्ठपुत्रः वेणुः निकटस्थे नगरे दशमकक्षायां पठन् आसीत्। निधिप्राप्तेः चतुर्थे दिने वेणुः यदा आरक्षकभटैः परिवृतः सन् मेल्कुडिग्रामम् आगतः तद्दृष्ट्वा ग्रामजनाः आश्चर्यान्विताः। केशवलुः अलीकधनस्य उत्पादनापराधाय बन्दीकृतः। गृहे अन्विष्टे सति 800 रूप्यकाणाम् अलीकधनं लब्धम्। कूपे अलीकधनोत्पादनसहकारीणि यन्त्राणि कानिचिदपि लब्धानि। सिङ्गपुर्यः तस्य पाचकः च पूर्वस्मिन् दिने एव नगरात् पलायितौ। पुनः कदापि न वशमागतौ। केशवलोः ज्ञानोदयः अभवत्। स्वर्णं रजतं च भूगतनिधित्वेन लभ्यते। किं जातुरूप्यकाणि लभ्येरन्? गर्वेण अन्धः अभवम् इति अवगतवान् सः। पलायनस्य न कोऽपि अवसरः इति स्पष्टम् अवगतवान् केशवलुः। सुधारणीयं। मम कारावासः तु अवश्यं भावि, किन्तु पत्नीपुत्रादयः विद्यमानया सम्पदा सुखं जीवन्तु इति निश्चितवान्। अधिवक्तुः साहाय्यम् अपि न स्वीकृतम्। स्वेन यावत् ज्ञातं तत् न्यायाधीशाय विनिवेद्य साक्षी नास्ति मम, अधिवक्तापि नास्ति इति कथितवान्। श्रीमतः मेल्कुडी केशवलुवर्यस्य मुत्तलै नगरस्य केन्द्रकारागृहे 9मे प्रविभागे 12 प्रकोष्ठे 888 संख्यावत् कारावासीरूपेण अवस्थानस्य चरित्रम् इदमेव। उपोद्घातावसरे मया कथिताः 3 सिद्धान्ताः निरूपिताः इति भवन्तः भावयन्ति किम्? धन्यवादः महोदय। कथाश्रवणं बहु सुन्दरं सम्यक् च आसीत्। अधुना वयम् अस्माकं विशेष अतिथेः अभिप्रायान् शृणुमः। अस्याः कथायाः विषये स्व अभिप्रायं वक्तुम् अहं रामचन्द्रमहोदयं प्रार्थयामि। हरि ओम्। सर्वेभ्यः नमस्कारः। वयं जानीमः जयरामस्य विषये अनेक भाषाज्ञः, लेखकः, कविः एवं बहुमुख सामर्थ्ययुक्तः जयरामः। तस्य अनुवाद सामर्थ्य यथा सः अनुवादं कृतवान्, अद्यतन विमर्शन दृष्ट्या वक्तुं प्रथमम् अहं कथां पठितवान्। कथायाः प्रवाहः सम्यक् आसीत्। अनन्तरं तमिळ् तथा अस्ति वा इति पुनः अहं तमिळ् भाषा कथामपि पठितवान्। यथा कल्की महोदयः लिखितवान्, तस्य कथायाः पठनसमये यः
भावः भाषाप्रवाहः आसीत्, एवमेव यद्यपि संस्कृते लिखितं तथापि संस्कृतकथापि समान प्रवाहः, भाषा कौशलं बहु सम्यक्। अतः सर्वेषां पक्षतः जयरामस्य कृते मम अभिनन्दनानि निवेदयामि। अनन्तरम् अद्यतन कथां पठितवान् श्रीधर महोदयः। तत्र सम्यक् पठितवान् इति सामान्यं वाक्यम्, उच्चारणं सम्यक् आसीत् तदपि सामान्यम्। विषयः विशेषतया कः यदा पश्यामः, आङ्ग्लभाषायां वदन्ति किल वाय्स् माड्युलेशन् इति। यदा सम्भाषणमस्ति द्वयोर्मध्ये, यद्यपि श्रीधरः एकः एव पठति तथापि द्वयोः मध्ये यथा सम्भाषणं प्रचलति तादृशं सः पठितवान्। वाय्स् माड्युलेशन्, अनन्तरं स्वरः, कथायाः भावम् अवगम्य भावपूर्वं सः पठितवान्। तेन कारणेन श्रोतॄणाम् उत्साहं वर्धते। अतः श्रीधरस्य कृतेपि मदीय अभिनन्दनानि निवेदयामि। विमर्शनात्मकदृष्ट्या किञ्चित् वक्तुमिच्छामि। वयं संभाषण प्रशिक्षण वर्गेषु शिबिरं यदा प्रशिक्षणवर्गं चालयामः तत्र LSRW इति एकस्मिन् विषये वयं वदामः। वस्तुतया भाषा अभिवृद्धिनिमित्तं सोपानानि कानि, क्रमः कः इति वक्तुं LSRW इति वदामः। लर्निंग नाम तत्र लर्निंग निमित्तं किं कुर्मः? L नाम लिसनिंग, S नाम स्पीकिंग, R नाम रीडिंग, W नाम राइटिंग। एतादृश सामर्थ्य चतुष्टयम् आवश्यकं भवति। प्रप्रथमम् आवश्यकं श्रवणम् इति। श्रवणं कृत्वा अनन्तरं वयमपि वक्तुं प्रयत्नं कुर्मः, तदेव भाषणम् इति वदामः। इतोपि दृढतया ज्ञातुं पठनं लेखनम् इति भवति। एवमेव अस्माकं भाषाज्ञानस्य वृद्धिः भवति इति वदामः। अतः अत्र वयं कथां श्रुतवन्तः, श्रीधरः कथां पठितवान्, वयं श्रुतवन्तः। अस्माकं पक्षतः प्रथमं श्रवणम् इति अभ्यासः जातः। अनन्तरं वयं प्रयत्नं कुर्मः चेत् भाषणम्, अनन्तरं कथा, कल्की कथा मंजरी पुस्तकं स्वीकृत्य पठनम्, अनन्तरम् एतादृशं वयमपि लिखामः इति लेखनम् इति। अतः सामर्थ्य चतुष्टयमपि आवश्यकं भाषाज्ञान वृद्ध्यर्थम्। अत्र पुस्तके स्थानत्रये मुद्रण दोषः अस्ति। तत्र पुटसंख्या 49 नाम 940 केशवलुः तत्र दोषः अस्ति। अहं किमर्थं वदामि, कदाचित् नूतनः पठति चेत् यथा पुस्तके अस्ति तथा एव पठन्ति, तदा अस्माभिः परिष्कारः करणीयः। तया दृष्ट्या वदामि। कुशवलुः इति तत्र अस्ति, केशवलुः स्थाने। एवमेव अविर्भवति इति अस्ति, आविर्भवति। अनन्तरं नावगतम् इति अस्ति, तत्र वक्तव्यं, तत्र लेखनं भवेत्, किन्तु नावगतम् इति अस्ति। अतः एतादृश पदानां परिष्कारः
वयम् अस्माकं पुस्तके परिष्कृत्य स्थापयामः। पठनसमये नूतनः यदा पठति तदा वयं सम्यक् वक्तुं शक्नुमः। यद्यपि परिष्कृत्य पठितवान् श्रीधरः, अतः वयं न ज्ञातवन्तः एव, किन्तु यदा पुस्तकं पश्यामः, सूक्ष्मतया पश्यामः, मुद्रणदोषाः सन्ति इति तस्य परिष्कारं कुर्मः। इदानीं कथा पठनम् अभवत्, अनन्तरं पुनः वयं पुस्तकं स्वीकृत्य कथां यदा पठामः, यदि पत्राचारद्वारा संस्कृतं पठन्ति छात्राः, ते यदि कथां पठन्ति, तेषां मनसि कीदृशी भावना भवेत् इति चेत्, एकं तु मया व्याकरणदृष्ट्या पाठाः पठिताः, तादृशप्रयोगाः सन्ति वा इति परिशीलनं कर्तुं शक्नुवन्ति छात्राः। उदाहरणार्थं वदामि, सौभाग्यम् इति आगच्छति, तत्र तद्धितप्रयोगः इति पठितवन्तः वयं। तत्र प्रयोगः अस्ति सौभाग्यम् इति तद्धितप्रयोगः, सुभगस्य भावः सौभाग्यम् इति। अतः अनन्तरम् एवमेव सौन्दर्यम् इति अस्ति, सुन्दरस्य भावः सौन्दर्यम्, अतः तद्धितप्रयोगः अत्र अस्ति इति वयम् अवगन्तुं शक्नुमः। अनन्तरम् अत्र व्याकरणदृष्ट्या केचन शब्दाः विशेषतया प्रयुक्ताः। उदाहरणार्थं वदामि, वक्तुम् आरब्धवान्, सामान्यं वक्तुम् इति वदामः। एवमेव वसितुम् इति वयं सामान्यतया वदामः। अत्र वस्तुम् आरब्धवान्, वस्तुम् इति शुद्धप्रयोगः। वयं सम्भाषणसन्दर्भेषु उषितुम् इति वदामः, तद् व्याकरणदृष्ट्या शुद्धं वा इति परिशीलनीयं, किन्तु उचितः शुद्धप्रयोगः वस्तुम् इति। एवमेव वस्तव्यम् इत्यपि शब्दः प्रयुक्तः। एवं व्याकरणदृष्ट्या शुद्धप्रयोगः अस्माभिः ज्ञातव्यः भवति। अनन्तरं वाचकादृते इति एकत्र आगच्छति। तत्र ऋते इति शब्दः यदा भवति, तत्र पञ्चमी विभक्तिः इति कारक प्रकरणे आगच्छति। अतः सः प्रयोगः अत्र कृतः, वाचकात् ऋते। तत्र सन्धि दृष्ट्या अपि एक उत्तम उदाहरणमस्ति। वाचकाद् ऋते इति तृतीया आगच्छति, दकारः तृतीयदकारः अस्ति। कारणं किं? तत्र जस्त्वसन्धिः। एवमेव अन्यत्रापि यावद्गृहीतं, तत्रापि जस्त्वसन्धिः। अतः सन्धिप्रयोगः कुत्र अस्ति वयं पठितवन्तः किल, इति स्मारयितुं वयं शक्नुमः। एवं विशेषशब्दाः के इति ज्ञातुम् अपि वयं शक्नुमः। अनन्तरं खाता मृत्तिकाम् इति आगच्छति। खन इति धातुः, तत्र खनति इत्येव, तत्र इक्तप्रत्ययः अस्ति। तत्र खातः, खाता, खातम्। अत्र मृत्तिकाम् इति अस्ति, अतः खाता मृत्तिकाम् इति। खनित, सामान्यतया वयं किं वदामः? खनित इति वदामः, किन्तु शुद्धप्रयोगः तु खात इति अस्माभिः ज्ञातव्यं भवति। एवं व्याकरणदृष्ट्या यद् वयं पठितवन्तः समानम् अस्ति वा कथम्, अनन्तरं तत्र विशेषप्रयोगाः सन्ति वा इत्यपि अस्माभिः ज्ञातव्यं भवति। अनन्तरं यदा अनुवादं करोति, उचितपदप्रयोगः, पदानि अन्विष्य सम्यक् प्रयोगः करणीयः भवति। अतः
उदाहरणार्थं द्वित्राणि पदानि वदामि। ताळ्वारम् इति एकः शब्दः आगच्छति। अत्र प्राङ्गणम् इति शब्दः प्रयुक्तः अस्ति। उत्तम प्रयुक्तः शब्दः प्रयुक्तः। अनन्तरं तमिळ् भाषायां तत्र लेवादेवी सैद् नाम आधुनिककाले कन्दुवट्टी इति वदामः। तत्र करं दत्त्वा इति प्रयोगः, सरलप्रयोगः, समानार्थप्रयोगः अपि आगच्छति। एवं कಳ್ಳनोटु कಳ್ಳप्पणम् इति वदामः किल तमिळ् भाषायां, तत्र अलीकधनम् सरलप्रयोगः अपि अस्ति, अनन्तरं सार्थयुक्तः प्रयोगः अपि अस्ति। अनन्तरं तमिळ् भाषायां प्राचीनकाले इदानीं स्टाण्डर्ड् 5th स्टाण्डर्ड् 6th स्टाण्डर्ड् इत्यादिकं वदामः किल, किन्तु प्राचीनकाले तदा ऐन्दावद् पारत्तिल् इति अस्ति, ऐन्दां फार्म् इति वदन्ति। आधुनिकदृष्ट्या यदा पश्यामः दशमकक्षायाम् इति अनुवादः कृतः अस्ति। अतः एकैकस्य पदस्य कः अर्थः, उचितः शब्दः संस्कृते किं तत् तत्र चित्वा लिखितमस्ति। अतः बहु किं वदामः, अस्माकं ज्ञानवृद्धिः भवति। तदर्थम् अस्माभिः अपि प्रयत्नः करणीयः भवति। अनन्तरं द्वित्रि अंशाः व्याकरणं विहाय इदानीं कथामध्ये तमिळ् मध्ये केशवलु नायडु इति लिखितमस्ति, किन्तु संस्कृते पश्यामः केशवलुः इत्येव अस्ति। तत्र सामान्यतया आधुनिककाले वयं जातिनामानि नामानां प्रयोगं न कुर्मः। अतः एव तत् मनसि निधाय केशवलुः इत्येव संस्कृते लिखितमस्ति। अनन्तरं यदा कथां पश्यन्तु, नायुडुवीथी इति तत्र अस्ति, किन्तु केशवलु नायुडु इति अन्यत्र न लिखितं, केवलं केशवलुः इति अस्ति। सामान्यं नायुडु इति यदा पश्यामः तत्र अधिकाः तेलुगुजनाः भवन्ति। केशवलुः इति नाम अपि सः तेलुगु इति कारणेन लेखकेन लिखितमस्ति। एवं एतादृशविषयाः तत्र उत्तमतया प्रतिपादिताः। यदा वयं कथां पठामः, तमिळ् मध्ये पठामः, संस्कृते पठामः, विमर्शनदृष्ट्या विश्लेषणदृष्ट्या यदा पश्यामः, तस्मिन् काले यदा कल्की महोदयः लिखितवान्, तस्मिन् काले समाजस्य स्वरूपं कथम् आसीत्, तस्य व्यवहारः, तत्सर्वं सः लघुकथामध्ये वर्णयति। तत्र धनसम्पादनविषये धार्मिकरीत्यापि धनं सम्पादयन्ति, अधार्मिकरीत्यापि धनं सम्पादयन्ति। एकैकस्य मनुष्यस्य इच्छा अस्ति भिन्नभिन्न स्वरूपेण। अनन्तरं कथं जनाः वञ्चनं कुर्वन्ति, अनन्तरं कारागृहविषये, अनन्तरं कृषिकार्यम् यदि पश्यामः लाभकरं नास्ति इति वयम् अवगच्छामः। अधुनापि एवमेव अस्ति। अनन्तरं तत्र रुचिम् उत्पादयति पठितॄणां। तत्र सः केशवलुः वदति, किमर्थं भवान् कार्यं कृतवान्, तया दृष्ट्या सम्भाषणं यदा भवति, ह्यः रात्रौ निद्रा नागता, अतः तत् पौर्णमी किल, अतः प्रकाशः आसीत्, अतः अहं खननं कृतवान् इति तादृशं कार्यं कृषिकार्यं कृतवान्। किन्तु वस्तुतया अमावास्या दिनम्, अग्रिमदिनम्। अतः किञ्चित् पठितॄणां मनसि अपि कथायाः गतिमध्ये अपि एक उत्साहः आगच्छति, पठितॄणाम् इतोपि सन्तोषः भवति। तया दृष्ट्या सः लिखितवान्। एवम् अन्तिमे कथायाः समापनसमये आरम्भे उक्तवान् सिद्धान्तत्रयं, किन्तु अन्तिमे
एवं सिद्धान्तत्रयं मया प्रतिपादितम् इति किमपि न उक्तवान्। सः किं वदति, मया कथिताः त्रयः सिद्धान्ताः निरूपिताः इति भवन्तः भावयन्ति किम् इति पठितॄणां मनसि भवन्तः एव चिन्तयन्तु इति स्थापितवान्। एवमेव कथालेखनस्य शैली अस्ति चेत् पठितॄणामपि उत्साहनिर्माणं भवति। तद्वारा वयं भाषाम् अपि सम्यक् अवगच्छामः। तया दृष्ट्या एषा कथा बहु उत्तमा कथा अस्ति। सारभूतेन नाम विषयः अपि उत्तमः विषयः, सरलः विषयः। अनन्तरम् अनुवाददृष्ट्या पश्यामः, बहु उत्तमतया अनुवादः कृतः अस्ति। इदानीम् एतादृशकथानां पठनं कृत्वा अनन्तरं कथं सः जयरामः अनुवादं कृतवान् तत्सर्वं किञ्चित् परिशील्य अस्माभिः युवगणे ये सन्ति विशेषतया तैः प्रयत्नः करणीयः। लघु लघु कथां स्वीकृत्य वयम् अनुवादं कर्तुं प्रयत्नं कुर्मः। तदा यथा जयरामः कल्की कथां लिखितवान् तादृशं भवन्तः अपि कथालेखन सामर्थ्ययुक्ताः भवन्ति, कथां लेखितुं शक्नुवन्ति। कल्की कथा मञ्जरी इव बहु कथा मञ्जरी निर्माणं प्रकाशनं कर्तुं संस्कृतभारती समर्था भवति। तदर्थं प्रयत्नं कुर्वन्तु इति उक्त्वा श्रोतॄणाम् आगन्तॄणां सर्वेषां कृते मदीय अभिनन्दनानि सन्तोषं च प्रकटीकृत्य विरमामि। वदतु संस्कृतं, जयतु भारतम्। नमस्कारः। धन्यवादः महोदय। महोदयः अभिप्रायान् उक्त्वा अग्रे अस्माकं ज्ञानवर्धनार्थम् अपि बहून् विषयान् उक्तवान् अस्ति। तदर्थं पुनः धन्यवादाः महोदय। शान्तिमन्त्रम् उक्त्वा समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।